शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अस्य श्रीकन्यका परमेश्वरी सहस्रनाम स्तोत्र महामन्त्रस्य समाधि ऋषिः श्रीकन्यका परमेश्वरी देवता अनुष्टुप् छन्दः वं बीजम् स्वाहा शक्तिः सौभाग्यनिधिकीलकम् श्रीकन्यका परमेश्वरी प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् वन्दे सर्वसुमङ्गलरूपिणीम् वन्दे सौभाग्यदायिनीम् वन्दे करुणामय सुन्दरीम् वन्दे कन्यका परमेश्वरीम् वन्दे भक्तरक्षणकारिणीम् वन्दे वासवीम् श्रीमन्तपुरवासिनीम् वन्दे नित्यानन्दस्वरूपिणीम् वन्दे पेनुगोण्डापुरवासिनीम्। ॐ श्रीकन्या कन्यकाम्बा च कन्यका परमेश्वरी कन्यका वासवी देवी माता वासव कन्यका मणिद्वीपाधिनेत्री च मङ्गला मङ्गलायनी गौतमी तीरभूमिस्था महागिरिनिवासिनी सर्वमन्त्रात्मिका चैव सर्वयन्त्राधिनायिका सर्वतन्त्रमयी भद्रा सर्वमन्त्रार्थरूपिणी सर्वज्ञा सर्वगा सर्वा ब्रह्म विष्णु समर्चिता नव्या दिव्या च सेव्या च भव्या सव्या सदव्यया चित्रकण्ठमदच्छेत्री चित्रलीलामयी शुभा वेदातीता वराश्रीदा विशालाक्षी शुभप्रदा शम्भुश्रेष्ठी सुता ईशा विश्वविश्वम्भरावनी गण्या विश्वमयी पुण्या अगण्या रूपसुन्दरी सगुणा निर्गुणा चैव निर्द्वन्द्वा निर्मलानघा सत्या सत्यस्वरूपा च सत्या सत्यस्वरूपिणी चराचरमयी चैव योगनिद्रा सुयोगिनी नित्यधर्मा निष्कळा च नित्यधर्मपरायणा कुसुमश्रेष्ठिपुत्री च कुसुमालय भूषणा कुसुमाम्बा कुमारी च विरूपाक्ष सहोदरी कर्ममयी कर्महन्त्री कर्मबन्धविमोचनी शर्मदा भर्मवर्माङ्गी निर्मला निस्तुलप्रभा इन्दीवरसमानाक्षी इन्दिन्दिरसमालका कृपाळिन्दा कृपावार्धिर्मणिनूपुरमण्डिता त्रिमूर्तिपदवीधात्री त्रिजगद्रक्षणकातरा सर्वभद्रस्वरूपा च सर्वभद्रप्रदायिनी मणिकाञ्चन मञ्जीरा अरुणाङ्घ्रिसरोरुहा शून्यमध्या सर्वमान्या धन्यानन्या समाद्भुता विष्णुवर्धन सम्मोहा कारिणी पापवारिणी सर्वसम्पत्करी सर्वरोगशोकनिवारिणी आत्मगौरव सौजन्या बोधिनी मानदायिनी मानरक्षाकरी भुक्तिमुक्तिदात्री शिवप्रदा निस्समा निरधिका चैव योगमाया ह्यनुत्तमा महा महाशक्तिररिवर्गापहारिणी भानुकोटिसहस्राभा मल्ली चम्पकगन्धिला रत्नकाञ्चन कोटीरा चन्द्रखण्डयुतालिका चन्द्रबिम्ब समास्याङ्का मृगनाभिविशेषिका रागरूपकपाषाढ्या अग्निपूज्या चतुर्भुजा नासा चाम्पेय पुष्पा च नासा मौक्तिकसूज्ज्वला कुरुविन्दकपोला च इन्दुरोचिस्मिताञ्चिता वीणा निस्वन सल्लापा अग्निशुद्धांशुकाञ्चिता गूढगुल्भा जगन्माया मणिसिंहासनस्थिता अप्रमेया स्वप्रकाशा शिष्टेष्टा शिष्टपूजिता चिच्छक्तिश्चेतनाकारा मनोवाचा मगोचरा चतुर्दश विद्यारूपा चतुर्दश कलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता चिन्मयी परमानन्दा विज्ञान घनरूपिणी ध्यानरूपा ध्येयाकारा धर्मा धर्मविदूरगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नेत्री चक्रराजनिकेतना ब्रह्मादिक सृष्टिकर्त्री गोत्री तेजस्वरूपिणी भानुमण्डल मध्यस्था भगवती सदाशिवा। आब्रह्मकीटजननी पुरुषार्थप्रदाम्बिका आदिमध्यान्तरहिता हरिब्रह्मेश्वरार्चिता नारायणी नादरूपा सम्पूर्णा भुवनेश्वरी राजराजार्चिता रम्या रञ्जनी मुनिरञ्जनी कल्याणी लोकवरदा करुणारसमञ्जुळा वरदा वामनयना महाराज्ञी निरीश्वरी रक्षाकरी राक्षसघ्नी दुष्टराजमदापहा विधात्री वेदजननी राका चन्द्रसमानना तन्त्ररूपा तन्त्रिणी च तन्त्रवेत्री च तन्त्रगा शास्त्ररूपा शास्त्राधारा सर्वशास्त्रस्वरूपिणी रागपाशा मनश्चापा पञ्चभूतमयी तथा पञ्चतन्मात्रविशिखा क्रोधाकाराङ्कुशाञ्चिता निजकान्तिभराखण्डा मण्डलाखण्डलार्चिता कदम्बमय ताटङ्का पद्मचाम्पेय गन्धिला सर्वविद्याङ्कुराशङ्क्या दन्तपङ्क्तिद्वयाञ्चिता सरसालाप माधुर्या जितवाणी विपञ्चिका दैवेयमणि चिन्ताका कूर्म पृष्ठपदद्वया नखकान्ति परिच्छन्ना नमद्व्रततमो गुणा मणिकिङ्किणिका दिव्या द्रशनादामभूषिता रम्भास्तम्भ मनोज्ञाति मनोज्ञोरुद्वयाञ्चिता पदशोभाजिताम्भोजा महागिरिपुरीश्वरी देवरत्नगृहान्तस्था सर्वब्रह्मासनस्थिता महापद्मवनस्थाना कदम्बवनवासिनी निजांश भाग प्रोल्लासी लक्ष्मी गौरी सरस्वती मञ्जुगुञ्जन्मणि मञ्जीरालङ्कृत पदाम्बुजा हंसिका मन्द गमना महासौन्दर्यवारिधि अनवद्यारुणागण्या चागण्या गुणदूरगा सम्पद्दात्र्याश्विनेयौघा देवव्रात सुसेविता गेयचक्ररथारूढा मन्त्रिण्याम्बा समर्चिता कामदानवद्याङ्गी देवर्षि स्तुतवैभवा विघ्नयन्त्र चमूभेत्री करोद्यन्यैकमाधवा सङ्कल्पमात्र निर्धूता विष्णुवर्धन वैभवा मूर्तित्रय सदा सेव्या समयस्था निरामया मूलाधारा भवा ब्रह्मा ग्रन्थि सम्भेदिनी परा मणिपूरान्तरावासा विष्णुग्रन्थि विभेदिनी आज्ञाचक्रगता माया रुद्रग्रन्थि विमोक्षदा सहस्रारा समारूढा सुदासार प्रवर्षिणी तटिद्रेका समाभासा षट्चक्रोपरिवासिनी भक्तिवश्या भक्तिगम्या भक्तरक्षणकातरा भक्तिप्रिया भद्रमूर्ति भक्त सन्तोषदायिनी सर्वदा कुण्डलिन्यम्बा शारदेड्या च शर्मदा साध्वी श्रीकर्युदारा चाधिकरी शम्भुमानिता शरश्चन्द्रमुखी शिष्टा निराकारा निराकुला निर्लेपा निस्तुला चैव निरवद्या निरन्तरा निष्कारणा निष्कळङ्का नित्यबुद्धा निरीश्वरी नीरागारागमदना निर्मदा मदनाशिनी निर्ममा सममा चान्या अनन्या जगदीश्वरी नीरोगा निरुपाधिश्च निरानन्दा निराश्रया नित्यमुक्ता निगमगा नित्यशुद्धा निरुत्तमा निर्व्याधिर्व्याधिमदना निष्क्रिया निरुपप्लवा निरहङ्कारा च निश्चिन्ता निर्मोहा मोहवारिणी निर्बाधा ममताहन्त्री निष्पापा पापनाशिनी अबेधा च साक्षिरूपा निर्भेदा भेदनाशिनी निर्नाशा नाशमदनी निर्लोभा लोभहारिणी नीलवेणी निरालम्बा निरापाया भवापहा निस्सन्देहा संशयघ्नी निर्भवा च निरिञ्चिता सुखप्रदा दुष्टदूरा निर्विकल्पा निरत्यया सर्वज्ञाना दुःखहन्त्री समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वतत्त्वस्वरूपिणी सर्वमाया महाशक्ति महासत्त्वा महाबला महावीर्या महाबुद्धिर्महैश्वर्या महागतिः मनोन्मनी महादेवी महापातकनाशिनी महापूज्या महासिद्धि महायोगीश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महायोगसमर्चिता प्रकृतिर्विकृतिर्विद्या सर्वभूतहितप्रदा शुचिस्वाहा च धन्या च स्वधा सुधा हिरण्मयी मान्या श्रद्धा विभूतिश्च ब्रह्म विष्णु शिवात्मिका दीप्ता कान्ता च कामाक्षी नित्यपुष्टा विभावरी अनुग्रहपदा रामा अनघा लोकवल्लभा अमाता च लोकमूर्ति लोकदुःखविनाशिनी। करुणा धर्मनिलया पद्मिनी पद्मगन्धिनी सुप्रसन्ना पुण्यगन्धा प्रसादाभिमुखी प्रभा पद्माक्षी पद्ममुखी च लोकमातेन्दुशीतला आह्लादजननी पुष्टा पद्ममालाधराद्भुता अर्धचन्द्रसुफाला च आर्यवैश्य सहोदरी वैश्य सौख्यप्रदा तुष्टा शिवा दारिद्र्यनाशिनी शिवदात्री च विमला स्वापिनी प्रीतिपुष्कला आर्या श्यामा सती सौम्या श्रीदा मङ्गलदायिनी भक्तगेह भरानन्दा सिद्धिरूपा वसुप्रदा भास्करी ज्ञाननिलया ललिताङ्गी यशस्विनी त्रिकालग्नोरु सम्पन्ना सर्वकालस्वरूपिणी दारिद्र्यध्वंसिनी कान्ति सर्वोपद्रववारिणी अन्नदा चान्नदात्री च अच्युतानन्दकारिणी अनन्ताच्युता व्यक्ता अव्यक्ता व्यक्तरूपिणी शारदाम्भोजपत्राक्षी शरश्चन्द्ररुचिस्मिता जया जयापकाशाशा अवकाशस्वरूपिणी आकाशमय पद्मस्था अनाद्या च त्वयोनिजा अबलाम्बाम्बिका गाधा आत्मज्ञा चात्मगोचरा आद्यानाद्यादिदेवी च आदित्यचय भास्वरा कार्तस्वर मनोज्ञाङ्गी कलकण्ठनिभस्वरा आत्मसूरात्मदयिता आधारा चात्मरूपिणी अनीशा काश्यपैशानी ईश्वरैश्वर्यदायिनी इन्द्रसूरिन्दुमाता च इन्द्रिया चेन्दुमण्डिता इन्दुबिम्बसमानास्या इन्द्रियाणां वशङ्करी एका चैकवीरा च ऐकैकारैकवैभवा ओघत्रयसुपूज्या च ओघसूरोघदायिनी वर्णात्मा वर्णनिलया षोडशस्वररूपिणी काळीकृत्या महारात्रिर्मोहरात्रिः सुलोचना।